ॐ विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्यात्मनि मायया बहिर्योद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। ॐ विश्वेशो जनको उमा च जननी गंगा च मातृश्वस भुण्ढिरभैरवदण्डपाणिसदृशः ज्येष्ठा मम भ्रातरः श्रीकाशीमणिकर्णिका च भगिनी भार्या ममेयं मतिः सत्कर्माणि वहन् सदैव सततं काश्यां कुटुम्बं मम। ॐ गुरुभ्यो नमः। जय जय जह्यजामजितदोषगृभीतगुणां त्वमसि यदात्मना समवरुद्धसमस्तभगः अगजगदोकसामखिलशक्त्यवबोधकते क्वचिदजयात्मना चरतोऽनुचरेन्निगमः बृहदुपलब्धमेतदवयन्त्यवशेषतया यत उदयास्तमयौ विकृतेर्मृदि वा विकृतात् अतरिषयो दधुस्त्वयि मनोवचनाचरितम् कथमयथा भवन्ति भुवि दत्तपदानि नृणाम् इति तव सूरयस्त्यधिपतेऽखिललोकमल क्षपणकथामृताब्धिमवगाह्य तपांसि जहुः किमुत पुनः स्वधाम विधुष्टाशयकालगुणाः परम भजन्ति ये पदमजस्रसुखानुभवम् धृतय इव श्वसन्त्य सुभृतो यदि तेनुविधा महदः मादयोण्डमसृजन् यदनुग्रहतः पुरुषविधोन्वयोऽत्र चरमोन्नमयादिषु यः सदसतः परं त्वमथ यदेष्वशेषमृतम् उदरमुपासते यतिरिशिवर्ष्मसुकुर्पदृशः परिसरपद्धतिं हृदयमारुणयोदहरम् तत उदगादनन्त तव धाम शिरः परमम् पुनरिह यत्समेत्य न पतन्ति कृतान्तमुखे स्वकृतविचित्रयोनिषु विषन्निव हेतुतया तरतमतश्च कास्य न लवत् स्वकृतानुकृतिः अथ वितथास्त्वमुष्ववितथं तव धाम समम् विरजधियोन्वयन्त्यभिविपण्यवैकरसम् स्वकृतपुरेष्वमीष्व बहिरन्तरसंवरण तव पुरुषं वदन्त्यखिलशक्तिधृतोंशकृतम् इति नृगतिं विविच्य कवयो निगमावपनम् भवत उपासतेऽङ्घ्रिमभवं भुवि विश्वसिताः दुरवगमात्मतत्त्वनिगमाय तवात्ततनोश्चरितमहामृताब्धिपरिवर्तपरिश्रमणाः न परिलसन्ति केचिदपवर्गमपीश्वर ते चरणसरोजहंसकुलसङ्गविशिष्टगृहाः त्वदनुपथं कुलायमिदमात्मसुहृत्प्रियवश्चरति तथोन्मुखे त्वयि हि ते प्रिय आत्मनि च न रमन्त्यहो असदुपासनयात्महनो यदनुशासया भ्रमन्त्युरुभये कुशरीरभृतः निभृतमरुन्मनोक्षदृढयोगयुजो हृदयन् मुनय उपासते तदरयोऽपि ययुः स्मरणात् स्त्रिय उरगेन्द्रभोगभुजदण्डविषक्तधियो वयमपि ते समाः समदृशोऽङ्घ्रिसरोजसुधाः क इह नु वेद बतावरजन्मलयोऽग्रसरम् यत उदगादृशिर्यमनुदेवगणा उभये तरहि न सन्न चासदुभयं न च कालजवः
किमपि न तत्र शास्त्रमवकृष्य सहित यदा जनिमसतः सतो मृतिमुदात्मनि ये च भिदां विपणमृतं स्मरन्त्युपदिशन्ति त आरोपितैः त्रिगुणमयः पुमानिति भिदायदबोधकृता त्वयि न ततः परत्र स भवेदवबोधरसे सदिव मनस्त्रिवृत्वैभात्य सदा मनुजात् सदभिमृशन्त्यशेषमिदमात्मतयात्मविदः न हि विकृतिं त्यजन्ति कनकस्य तदात्मतया स्वकृतमनुप्रविष्टमिदमात्मतया वसितं तव परिये चरन्त्यखिलसत्त्वनिकेततया त उत पदाक्रमन्त्य विगणय्य शिरोन्निरितेः परिवयसे पशूनिव गिरा विबुधान पितांस् त्वयि कृतसौहृदाः खलु पुनन्ति न ये विमुखाः त्वमकरणः स्वराडखिलकारकशक्तिधरस् तव बलिमुद्वहन्ति समदन्त्यजया निमिषाः वर्षभुजोऽखिलक्षितिपतेरिव विश्वसृजो विदधति यत्र एत्वधिकृता भवतश्चकिताः स्थिरचरजातयः स्युरजयोत्थनिमित्तयुजो विहर उदीक्षया यदि परस्य विमुक्तततः न हि परमस्य कश्चिदपरो न परश्च भवेत् वियत इवापदस्य तव शून्यतुलां दधतः अपरमिता ध्रुवास्तनुभृतो यदि सर्वगतास्तर्हि न शास्यतेति नियमो ध्रुवनेतरतः अजनिचयन्मयं तदविमुच्य नियन्तृ भवेत् सममनुजानतां यदमतं मतदुष्टतया न घटत उद्भवः प्रकृतिपुरुषयोरजयोरुभया भवन्त्यसुहृतो जलबुद्बुदवत् त्वयि त इमे ततो विविधनामगुणैः परमे सरित इवार्णवे मधुनिलिल्युरशेषरसाः नृषु तव मायया भ्रमममैश्वमवगत्यभिषम् त्वयि सुधियो भवेदधति भावमनुप्रभवम् कथमनुवर्ततां भवभयं तव यद्भ्रुकुटिः सृजति मुहुस्त्रिणेमिरभवच्छरणेषु भयम् विजितहृषिकवायुभिरदान्तमनस्तुरगम् य इहैतन्ति यन्तुमतिलोलमुपायखिदः व्यसनशतान्विताः समवहाय गुरोश्चरणम् वणिज इवाजसन्त्यकृतकर्णधरा जलधौ स्वजनसुतात्मदारधनधामधरा सुरथैस्त्वयि सति किं नृणां श्रयत आत्मनि सर्वरसे इति सदजानतां मिथुनतो रतये चरतां सुखयति कोन्विहस्वविहतेन् स्वनिरस्तभगे भुवि पुरुपुण्यतीर्थसदनान्ऋषयो विमदास्त उत भवत्पदाम्बुजहृदोघभिदङ्घ्रिजलाः दधति सकृन्मनस्त्वय्य आत्मनि नित्यसुखे न पुनरुपासते पुरुषसारहरावसथान् सत इदमुत्थितं सदिति चेन्ननु तर्कहतं व्यभिचरति क्वच मृषा न तथो भययुक् व्यवहृतये विकल्प इषितोन्धपरम्परया भ्रमयति भारती त उरुवृत्तभिरुक्थजडान् नैरिदमग्र आसन भविष्यदतो निधना दनुमितमन्तरा त्वयि विभाति मृषैकरसे अत उपमीयते द्रविणजातिविकल्पपथैर्वितथमनोविलासमृतमित्यवयन्त्यबुधाः स यदजया त्वजा मनुषयितगुणाश्चजुषन् भजति स्वरूपतां तदनु मृत्युमपेत भगः
त्वमुत जहासितामहिरिव त्वजमात्तभगो त्वमुत जहासितामहिरिव त्वमजात्तभगो त्वमुत जहासितामहिरिव त्वचमात्तभगो महसि महीयसेष्टगुणिते परिमेय भगः यदि न समुद्धरन्ति यतयो हृदि कामजटा दुरधिगमो सतां हृदि गतो स्मृतिकण्ठमणिः असुत्रिपयोगिनामुभयतोऽप्यसुखं भगवन् न पगान्तकादनधिरूढपदादभव भवतः न समुद्धरन्ति यतयो हृदि कामजटा दुरधिगमो सतां हृदि गतो स्मृतिकण्ठमणिः असुतृपयोगिनामुभयतोऽप्यसुखं भगवन् नन्नपगतान्तकादनधिरूढपदाद्भवतः त्वदवगमी न वेत्ति भवदुत्थसुभाशुभयोर्गुणविगुणान्वयास्तर्हि देहभृतां च गिरः अनुयुगमन्वहं सगुणगीतपरम्परया श्रवणभृतो यतस्त्वमपवर्गगतिर्मनुजैः द्विपतय एव तेन यौरन्तमनन्ततया त्वमपि यदन्तराण्डनिचयाननुसावरणाः सैव रजांसि वान्ति वयसा सह यक्षुतया त्वयि फलन्त्यतन्निरसन्निरसन्निरासनेन्न भवन्निधनाः द्विपतय एव तेन ययुरन्तमनन्ततया त्वमपि यदन्तराण्डनिचयाननुसावरणाः खैव रजांसि वान्ति वयसा सह यक्षुतयस्त्वयि फलन्त्यतन्निरसनेन भवन्निधनाः। ओम तत्सत। इस प्रकार से श्रीमद्भागवत महापुराण के अंतर्गत दसम स्कंद के 87 अध्याय में 87, संस्कृत में हम उसे सप्ताशीतितमः कहते हैं। वेदों ने, चारों वेदों ने भगवान की स्तुति की है। यह हम समस्त सनातन धर्मियों के लिए कल्याणकारी है, उत्कर्षकारक है और भगवत प्राप्ति का मार्ग है। हरि ओम तत्सत, हरि ओम तत्सत, हरि ओम तत्सत।